श्रीमद्भगवद्गीते पदनेटाम् अध्यायं मोक्षसंन्यासयोगम् अर्जुन उवाचा संन्यासस्य महाभागो तत्त्वमिच्छामि भीतितुम् त्यागस्य च कृषिकेश पृथक्केषु निषूदन श्रीभगवान् वच काम्यानां कर्म न्यासं संन्यासं कवयो वितुः सर्वकर्मफलत्यागं प्रागुस्त्यागं विषक्षनाग त्याज्यन्तोषपदित्येके कर्मभागुर्मिण मनीषिणः यज्ञतानत्तपः कर्म न त्याजमिति चापरे निश्चयं शृणु तत्र त्यागे भर्दसत्तम व्याघो हि पुरुषो व्याक्र त्रिवितक् सम्प्रकीर्तितः यज्ञतान तपः कर्म न त्याजं कर्म कार्यमेव तत् यज्ञोदानं तपच्चैव पावनानि मनीषिणाम् एदान्यपि कर्माणि सङ्घं त्यक्त्वा बलानि च कर्तव्यानीति मे पात्र निर्जितं मतमुत्तमं नियतस्य तु संन्यासकर्मणो नोपपत्यते மோகத்தாசரிக்கீ துமி எத் காயக்லே சய தியஜேத் சகம் நகலம் லபேத் காரியம் கர்ம நயத்திரி அர்ஜுன சங்கம் தியாஃபாத்விக்கோமேகல न कुचलं कर्म कुशलेनानुसज्यते त्यागी सत्त्वसमाविष्टो मेधाविच्छिन्नसंशय नहि देहपृथाचख्यं त्यक्तुं कर्म कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यपि दीयते अनिष्टमिष्टमिष्टं च त्रिविधं कर्म नक्फलम् भवत्यत्यागिनां प्रेत्य प्रीत्य न तु सन्न्यासी क्वचित् पञ्चैतानि महाबाहो कारणानि निबोत्तमे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथक्विधं विविधा च पृथक् चेष्टा दैवञ्चैवत्रपञ्चमं शरीरवाङ्मनोपर्यत् कर्मप्रारभते नरः न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तच्चैवं सति कर्तारमात्मानं केवलं तु यः न स पच्यति दुर्मतिः यस्य कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् न निपत्यते ज्ञानं ज्ञेयं परिज्ञादा त्रिविता कर्म शोधना करणं कर्म कर्तेति त्रिवितः कर्मसङ्ग्रहः ज्ञानं कर्म च कर्ता च त्रिदैव गुणभेदतः प्रोचते गुणसङ्ख्येन सङ्ख्यानि यदावत् श्रृणुतान्यपि सर्वभूतेषु येनैकं भावमौ मीक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धिसात्विकं पृथक्त्वेन तु यज्ञानं नानाभावान् पृथक्वितान् वेति सर्वेषु भूतेषु तज्ज्ञानं विद्धिराजसं यत् कस्मिन् कार्ये सक्तमकैमकैतुकम् अधत्वार्तव तल्पं च तत्तामसमुताकृतं नियतं सङ्करहितमरागत्वेष तत्कृतम् अबलप्रेप्सु नो कर्म यत्तत्सात्विकमुच्यते यत्तु कामीप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तत्राजसमुदाकृतम् अनुपन्तं क्षयं हिंसा मनपेक्ष च बौरुषं कर्म यत्तत्तामसमुच्यते मुक्तसङ्कोनकं वादी तृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्यो निर्विकारकर्ता सात्विक उच्यते राज्ञीकर्मबलप्रेप्सोर्लुब्धो हिंसात्मकोऽषिः हर्षशोगान्वितः कर्ता राजसः परिकीर्तितः अयुक्तक् प्राकृतक्स्तप्तक्षडो नैष्कृतिकोलसः विषादि दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेभेदं त्रुदे गुणतस्त्रिवितं शृणु प्रोच्यमाणमशेषेण पृथक्त्वेन धनञ्चय प्रवृद्धिं च निवृद्धिं च कार्याक का। कार्याकार्ये पह्यापही बन्तं मो शञ्चया वेति बुद्धिक्सा पार्थसात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च अयतावत् प्रजानाति बुद्धिक्सा पार्थराजसी अधर्मं धर्ममिति या मन्यते तमसामृतां सर्वार्थान् विपरीतां च बुद्धिक्सा पार्थतामसी धृत्यायया धारयते मनः प्राणेन्द्रियक्रियाङ्गयोगिना व्यपिचारिण्या त्रुदिक्सा पार्थसात्विकी यया तु धर्म धर्मकामार्तान् तृत्याधारयतेऽर्जुन प्रसङ्गेन फलाकाङ्क्षी त्रुदिक्सा यया स्वप्नं पयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधाुदिक्सा पार्थतामसि सुगं पितानि त्रिविधं शृणु मे परदर्शभ अप्यासा त्रमते यत्र दुःखातञ्च नि गच्छति यत्ततक्रे विषमिव मृतोपमं तत्सुखं सात्विकं आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगात् मृतोपमं परिणामे विषमिव तत्सुखं राजसंस्मृतम् यदक्रे सानुबन्ते च सुगमो गणमात्मनः मित्रालस्य प्रमादोत्थं तत्तामसमुदाकृतं न तदस्ति कृदिव्यां वा दिविदेवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यते भिक्स्यात्रिभिर्ग्नैः ब्राह्मणक्षत्रियभ्यसां सूत्राणञ्च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैः ैहि समोतमस्तभक्शौचं शातिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्मस्वभावजं सौर्यं तेजोत्रुदिर्दाक्ष्यं युद्धे साप्यला साप्यपलायनं तानमीश्वरभावक्षात्रं कर्म कर्मस्वभावजं कृषिकौरक्षवाणिज्यं वैश्यकर्मस्वभावजं परिसर्यात्मकं कर्म सूत्रस्यापि स्वभावजम् स्वे स्वे कर्मण्य कर्मण्यपिरदक् संसिद्धिं लभते नरः स्वकर्म निरतक्सिद्धिं यथा विन्तति तच्छृणु यतक् प्रवृद्धिर्भूतानां येन सर्वमिदन्ततं स्वकर्मणा तपच्यर्च्यसिद्धिं विन्तति मानवः श्रेयान् स्वधर्मो विगुण परधर्मा स्वनिष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम्

नैष्कर्म्यसिद्धिं परमां संन्यासा न नाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोत्तमे समाने समासेनैव कौन्तेयनिष्ठायानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानं नियं य सदान् विषयान्स्तक्त्वा रागत्वे शौयुधस्य च विविक्तसेवी लक्वासी यदवाक्कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं फलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममग्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न चोसो धनिकाङ्क्षति समक्सर्वेषु भूतेषु मद्भक्तिं नपति पते परां भक्त्या मामपि जानाति यावान्यच्चास्वि तत्त्वतः ततो मां दत्वा तत्त्वो ज्ञात्वा विचते विचते तदनन्तरं सर्वकर्माण्यपि सदा गुर्वाणो मत्वे वाश्रयः मत्प्रसादात् तवाप्नोति शाश्वतं पदमौ ये, पदमौयम् सेदसा सर्वकर्माणि मयि संयस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित् मच्चित्तसतम्भव

मित्यैष व्यवसायस्ते स्ते प्रकृतिस्त्वां नि स्वभावजेन कौन्तेय निबर्तत् स्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्यवशोभितत् ईश्वरत्सर्वभूतानां कृते सोर् कृते सेर्जुनधिष्ठति प्रामयन् सर्वभूतानि यन्त्रा यन्त्रारूढानि यं, मायया तमेव चरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं सत्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गोह्याद्गोह्यतरं मया विमृच्यैतदशेषेण यदेच्छसि तथा गुरु सर्वगुह्यतमं भूय शृणु मे परमं भजग इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तो मद्याजि मां नमस्कुरु मामेवैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा इदं ते नादपस्काय नाभक्ताय गताचन न ना चाशुश्रुषवे वाच्यं न च मां योग्यसूयति ययिमं परं गुह्यं तद्भक्तेष्वपितास्यति भक्तिं मयि परां गृत्वा मामेवैष्यत्यसंशयः न च तस्मान्मनुष्येषु कक्षिन्मे प्रियकृत्तमः भविता न च मे तस्मादन्यत्प्रियतरो भुवि यते च यैमं धर्म्यं संवाद संवादमावयोग ज्ञानयज्ञेन ते स्यामिति स्या, मे मतिः श्रद्धा वाननसूयच्च शृणुयात् अपि यो नरः लोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदे दश्रुतं पार्थ त्वयैकाग्रेण सेतसा कच्चित् ज्ञानसम्मोहप्रनष्टस्ते धनञ्जय अर्जुनो वाचा नष्टो मोघस्मृतिर्लब्धा त्वत्प्रसादान् स्थितोऽस्मि कथसन्तेह करिष्ये वचनं तव वाच इद्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रौष मद्भुतं रोमकर्षणं व्यासप्रसादात् श्रुतवान् एतत् परं योगं योगेश्वरात् कृष्णात् साक्षात् कथयत् कदयदक् स्वयं राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतं केशवार्जुनयो पुण्यं घृष्यामि च मुहुर्मुहु दच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरिः विस्मयो मे महान् राजन् घृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पातो धनुर्धर तत्र श्रीर्विजयो बोधिर्ध्रुवाणीधिर्मधिर्मम यदि श्रीमहाभारते सदसाहस्यां संहितायां च संहितायां वैयासिक्यां भीष्मबर्वणि श्रीमद्भगवद्गीता श्री उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम अष्टदशोऽध्यायः